अनादिरूपायै नमः भो अतिघोराय नमः हो अथर्वणभद्रकाण्यै नमः ॐ उग्रकृत्यायै नमः ॐ उत्कृष्टायै नमः ॐ कलायै नमः ॐ कलाप्रियायै नमः ॐ हौल्यै नमः ओ कालकामिने नमः ओ कमलाले नमः ओ कमलास्याले नमः ओ कलास्याले नमः ओ कमलावती नमः ओ कुलीने नमः ओ कुटिलाले नमः ओ कांतारे नमः ओ ओकिलाकुलभाषिने नमः ॐ केण्डै नमः ॐ कलायी नमः ॐ काण्डै नमः ॐ कालिकाय नमः ॐ कपालिञ्जै नमः ॐ कपालकढ्वाङ्गधारिन्य नमः ॐ कपालमालालङ्कृताय नमः ॐ केशिय नमः ॐ ताय नमः ॐ कौशाम्भ्यै नमः ॐ ताणरात्रिप्रत्यङ्गिराय नमः ॐ केशवप्रियायै नमः ॐ काश्यै नमः ॐ काशापहायै नमः ॐ काशिसङ्कासाय नमः ॐ केशधायिन्यै नमः ॐ नमःण्डल्यै नमः ॐ कुण्डलीस्ताय नमः ॐ कुण्डलाङ्गलमण्डिताय नमः ॐ कुशाभास्यै नमः ॐ कुमुदिन्यै नमः ॐ कुमुदप्रीतिवर्धिन्यै नमः ॐ कुञ्जितकेशिन्यै नमः ॐ कुन्दप्रियायै नमः ॐ कुन्दरुच्यै नमः ॐ ॐरङ्गमदमौलिन्यै नमः ॐ ङ्गनयनाय नमः ॐ कुन्दाय नमः ॐ गुरुवृन्दाभिनन्दिन्यै नमः ॐ कुसुम्भकुसुमायै नमः ॐ किञ्चित् वनत्किङ्किणीकाय नमः ॐ पठ्यै नमः ॐ कठोरायै नमः ॐ करणाय नमः ॐ कण्ठाय नमः ौमुद्यै नमः ओं कम्बुकण्ठिन्यै नमः ओं तपर्णिन्यै नमः ओं कपटिन्यै नमः ओं कठिन्यै नमः ॐ कालकण्ठिकायै नमः ओं विमृहस्ताय नमः ओं कृष्णान्ध्री नमः ॐ कुमार्यै नमः ॐ कुसुमक्रियायै नमः ॐ कुञ्जरस्ताय नमः ॐ कुञ्जरदायै नमः ॐ कुम्भिन्यै नमः ॐ कुम्भस्तनद्वयायै नमः ॐ कुम्भिकायै नमः ॐ करभोरवे नमः ॐ कदलीदलसानिन्यै नमः ॐ कुटिताय नमः ोटरस्थायै नमः ॐ गङ्गायै नमः ॐ गन्धसेदराय नमः ॐ एकान्तवासिन्यै नमः ॐ किञ्चित्तम्बमानशिरोरुहायै नमः ॐ कादम्बर्यै नमः ॐ कदम्बस्थायै नमः ॐ कुङ्कुमप्रेमधारिण्यै नमः Oh, ुम्बिनिप्रियायुक्ताय नमः ॐ क्रतवे नमः ॐ oh, क्रतुकर्यै oh, नमः ॐ oh, प्रियाय नमः ॐ oh, तात्यायन्यै नमः ॐिताय oh, नमः ॐ oh, सात्विकीयप्रवर्तिन्यै नमः ॐ oh, कामपत्यै नमः कामधात्रे नमः ॐ कामेश्यै नमः ॐ कामन्दिताले नमः ॐ कामरूपालये नमः ॐ कामगत्यै नमः ॐ कराळवदनाय नमः ॐ कामाख्यै नमः ॐ काममोहिताय नमः ॐ खड्गिण्यै नमः ल्यै नमः ॐ सञ्जायै नमः जगीटीक्षणाय नमः कलायै नमः करकाये नमः ॐ करनासाय नमः खेलनप्रियाये नमः ंशवे नमः केडिन्यै नमः खड्वाङ्गधारिण्यै नमः ॐ कलकण्ठिन्यै नमः ॐ दिख्यात्यै नमः ॐ कण्ठवीस्थिताय नमः ॐ कण्ठप्रियायै नमः ॐ कण्ठकलाख्यायै नमः ॐ सेन्दुकण्ठायै नमः ॐ कञ्चन्यै नमः ॐ नमः ॐ गङ्गायै नमः ॐ गोदावर्यै नमः ॐ गौर्यै नमः ॐ गोमत्यै नमः ॐ गौतम्यै नमः ॐ म्यविद्याय नमः ॐ भौगद्यै नमः ॐ जगणाय नमः ॐ दुड्यै नमः ॐ गरुड्वजाय नमः गीतालै नमः ॐ गीतप्रियाय नमः ॐ गोत्रालये नमः ॐ गोत्रक्षयकलिने नमः ॐ गतादै नमः ॐ गिरिभूपालदुहिताय नमः ॐ भोगाल नमः गोकुलवर्धिन्यै नमः ॐ हस्तन्यै नमः धनरुच्चे नमः ॐ धनोर्वे नमः ॐ धननिस्पनालये नमः ॐ कूर्तारिण्ये नमः ॐ ॐतकर्म्ये नमः ॐ कुपूतपरिवारिताय नमः ॐ घण्टानादप्रियाय नमः ॐ घण्टाय नमः ॐ घनालये नमः ॐ घोरप्रवाहिन्यै नमः ॐ घोररूपालै नमः ॐ घोराले नमः ॐ घोररूपिण्यै नमः ॐ घोररूपेण भासिताले नमः ॐ भूरिप्रीत्यै नमः ॐ घनाञ्जन्यै नमः ॐ धृताश्यै नमः ॐ घनमुष्ट्यै नमः ओम् टायै नमः ॐ घटामृताय नमः ॐ घटास्याय नमः ॐ घटनाद्यै नमः ॐ घातबाधविवारिण्यै नमः ॐ चञ्चरीकायै नमः ॐ चकोर्यै नमः ॐ चामुण्डाय नमः ॐ चीरधारिण्यै नमः चातुर्ये नमः ॐ चपलाय नमः चारवे नमः चतुश्चिरन्दनाय नमः ॐ चाकाशियाय नमः ॐ चामीकरसव्याय नमः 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 चामिन्यै नमः चपलाय नमः ॐ शम्भवे नमः ॐ चिन्तायै नमः ॐ चिन्तामण्यै नमः ॐ चितायै नमः ॐ चातुर्वर्णमय्यै नमः ॐ चञ्चश्चौराय नमः ॐ चापायै नमः ॐ चमत्रत्यै नमः ॐ चक्रवर्तिमध्वे नमः ॐ चक्रायै नमः ॐ चक्राङ्गायै नमः ॐ चक्रमोदिन्यै नमः ॐ चेतश्चल्यै नमः ॐ चित्तवृद्ध्यै नमः ॐ अचेतायै नमः ॐ चेतनप्रदायै नमः ॐ चम्बकप्रीतायै नमः ॐ चण्ड्यै नमः ॐ चण्डालवासिन्यै नमः ॐ चिरञ्जीविन्यै नमः ॐ चिन्तातुमूलनिवासिन्यै नमः ॐ चरिताय नमः ॐ चक्रमध्यस्थाय नमः ॐ चित्राय नमः ॐ चेतकन्यै नमः ॐ चिताय नमः ॐ सुन्दरी बालयिज्ञै नमः ॐ सुन्दरीभणिभस्मनाय नमः ॐ चलिन्यै नमः ॐ छलवच्चिन्नाय नमः ॐ चिटिकाय नमः ॐ छेदकृत्यै नमः ॐ छग्न्यै नमः ॐ चान्दस्यै नमः ॐ चायाय नमः जयाल नम ओं नमः नम ओं जागे नम ओम जृं्य नम ओं जामलायुलाय नम ओं जय नम ओं जयाल नम जाभ्यजाभ्या नम ओं जगज्जन्य नम जम्मूप्रिियाय नम ओयस्ताय नम ओ जंगमा नम ओम जंगमक्रियाय नम ओ जम ंतुनाय नम ओ जरत्कर्णा नम ओ जरदा नम ओम जाताय नम जटाजूटधारिण्यै नमः ॐ जीवनस्थाने नमः ॐ जीभूतसदृशच्छवले नमः ॐ जन्याय नमः ॐ जनहिताय नमः ॐ जायालये नमः ॐ जह्लये नमः ॐ जम्भिरलाे नमः ॐ जवदालय नमः वाहाय नमः ॐ जमान्यै नमः ॐ ज्वरहाय नमः ॐ ज्वराय नमः ॐ ज्वालाकरालवदनालय नमः ॐ जञ्झनिलमयै नमः ॐ जञ्झाल नमः ॐ जलत्तारकराचराय नमः य नमः ॐ जस्यक्रतवे नमः जम्भायमत्राशनिवारिण्ये नमः ॐ टङ्कारस्त्राय नमः ॐ कयै नमः सङ्काराकारणाय नमः तस्यै नमः सगुराय नमः ीकृत्यै नमः ॐ दिण्डीरवसनानतायै नमः ॐ दण्डानीलमय्यै नमः ॐ दण्डायै नमः ॐ ॐणत्तारकराय नमः ॐ ॐसायै नमः ॐ गमरुकधारिण्यै नमः ॐ ॐकिन्यै नमः ॐ ्यै नमः ॐ डाकिनी दाकिनीबलिसेविताय नमः ॐ दिण्डिमध्वनिनन्दिन्यै नमः ॐ दर्काप्रियस्वनायै नमः ॐ दर्कायै नमः ॐ दम्भिन्यै नमः ॐ तापिन्यै नमः ॐ अरुण् नमः ॐ कुन्दिलायै नमः य नमः ॐ तामस्यै नमः ॐ तपप्रियाय नमः ॐ ताम्राय नमः राम्राम्बराय नमः काल्यै नमः ॐ कालीकलविभूषिण्यै नमः त्रैलोक्यविजयाय नमः ॐ तुरङ्गाय नमः रिताय नमः ॐ कोतालय नमः ॐ कोतलाय नमः ॐ तालिन्यै नमः ॐ तुलाय नमः ॐ तापत्रयहराय नमः ॐ ताराय नमः ॐ तालकेश्यै नमः ॐ कमालिन्यै नमः मालदलवत् नमः ॐ तालस्वनवत्यै नमः ॐ तमायै नमः ॐ तामस्यै नमः ॐ समिश्राय नमः ॐ त्रिय नमः ॐ तीव्राय नमः ॐ तीव्रपराक्रमाय नमः ॐ तटस्याखिलाय नमः ॐ कैलाध्याय नमः ॐ तारुण्यै नमः ॐ तवनद्युज्ञै नमः ॐ तिलोत्तमायै नमः ॐ तिलककृते नमः ॐ तारकाधीशशेखरायै नमः ॐ तिलपुष्पप्रियायै नमः ॐ तारायै नमः ॐ ुजुण्डिन्यै नमः ॐ स्थाणुपत्यै नमः ॐ स्थितिकन्यै नमः ॐ स्थलस्थायै नमः स्थलवर्धिन्यै नमः ॐ स्थित्यै नमः ॐ स्थैर्याय नमः स्थविष्ठायै नमः ॐ स्थावत्यै नमः ॐ स्थूलनिग्रहाय नमः दण्डिन्यै नमः ॐ दण्डिन्यै नमः ॐ दीनाय नमः ॐ दरिद्राधीनवत्सराय नमः ॐ देव्यै नमः ॐ देवमध्ये नमः ॐ दैत्यधमन्यै नमः ॐ दन्तभूषणायै नमः ॐ दयावत्यै नमः ओम् दमवत्यै नमः ॐ दमदाने नमः हों दाडिमस्तन्ये नमः हों दन्तशूकनिभायै नमः ॐत्यधारिण्यै नमः ॐ दुष्टग्रहविनाशिन्ये नमः ॐ देवदाननायै नमः ॐ दोलाक्रीडायै नमः ॐ दयालवे नमः दम्पत्यै नमः ॐ देवतामय्यै नमः ॐ दिविकनकाम्बोनुभायै नमः ॐ दशायै नमः ॐ दिव्यकनकाम्बोनुभाय नमः ॐ दीपस्थितायै नमः ॐ दोषादोषहर्यै नमः ॐ दोषकारिण्यै नमः ॐ दुर्गायै नमः ॐ दुर्गारूपाये नमः ओम दुर्गाक्षमन्ये नमः ओम दुर्गमाये नमः ओम दुर्गवासिन्ये नमः ओम दुर्गंधनाशिन्ये नमः ओम दुस्ताये नमः ओम दुस्वप्नसंहारिन्ये नमः ओम दुर्वाराये नमः ओम दुन्दुभिध्वनाये नमः ओम जि नम धूरवासी नम नरदाई नम ओं दाहाय नम ओं दात्रेय नम ओं दयादाई नम ओं दुहिताय नम ओं दशाई नम दुंधराय नमः ॐ ौरेयै नमः ॐ धनयुण्यै नमः ॐ धीरायै नमः ॐ धीराधरित्रै नमः ॐ धर्मदायै नमः ॐ धीरमानसायै नमः ॐ धनधराय नमः ॐ नमः ॐ धूर्तायै नमः परिग्रहाय नमः ॐ धूमलोचनाय नमः ॐ धूमवर्णालय नमः ॐ धूमपानाय नमः ॐ धूमलाय नमः ॐ धूममोदिन्ये नमः ॐ नमः ॐ नमःदाय नमः ॐ नन्दिन्यै नमः ॐ न्दपालिकाय नमः ॐ नागेन्द्रभूषणाय नमः ॐ नागपाशधारिण्ये नमः ॐ नवीनायै नमः ॐ नर्मदायै नमः ॐ नर्मेम्यै नमः ॐ नियमनिश्चयायै नमः ॐ नरशिरोमालालंकृताय नमः ॐ निर्मलाय नमः ओ निगमाचाराय नमः ओ निकाय नमः ओ नग््याय नमः ओ मिन्य नमः ओ निग्रहानुग्रहाय नमः ओ ज्ञानाय नमः ओ निरन्तराय नमः ओ मिघ्नये नमः निल्लेवाय नमः ॐ निर्गुणालय नमः ॐ नित्याय नमः ॐ नत्यै नमः ॐ नीलग्रीवाय नमः ॐ निरीहाय नमः ॐ निरञ्जनाय नमः ॐ निरञ्जनजनेनै नमः ॐ नवनेतप्रिलाय नमः ॐ नार्यै नमः ॐ नरकार्णवतारिण्यै नमः ॐ नारायण्यै नमः ॐ निराकाराय नमः ॐ निपुणाय नमः निपुणप्रियाय नमः ॐ निशाय नमः ॐ निद्राय नमः ॐ नरेन्द्रस्थाय नमः ॐ नमिता नमःतानमिताय नमः ॐ निर्गुण्डिकाय नमः ॐ निर्गुण्डाय नमः ॐ निमांसाय नमः शिगाभिधाय नमः ॐ पताकिन्यै नमः ॐ पदाकाय नमः ॐ फलप्रीतियशस्विन्यै नमः ॐ परमन्त्रयन्त्रतन्त्राकर्षणाय नमः ॐ दीनाय नमः ॐ दीनस्थनाय नमः ॐ ग् नमः ॐ भवनाशनसायिन्यै नमः ॐ पराय नमः ॐ पराकलायै नमः परमेश्वरप्रियायै नमः ॐ पाकाय नमः ॐ पाककृत्यरतिप्रियाय नमः ॐ पवनस्थायै नमः ॐ सुपवनाय नमः ॐ तपसिप्रीतिवर्धिन्यै नमः ॐ पशुवृद्धिकर्यै नमः ॐ पुष्ट्यै नमः ॐ ॐषण्यै नमः ॐ पुष्पवर्धिन्यै नमः ॐ पुष्टिन्यै नमः ॐ पुस्तककलायै नमः ॐ उन्नागतलवासिन्यै नमः पुरन्दरप्रियायै नमः ॐ प्रेतवाहनाय नमः ॐ प्रीत्यै नमः ॐ पुरमार्गनिवासिन्य नमः ॐ पेचायै नमः ॐ पाशतराय नमः ॐ पाशबन्धाय नमः ॐ पांशुलाय नमः ॐ प्रसवे नमः पटाय नमः ॐ पटाशाय नमः ॐ परमन्त्रविदारिण्यै नमः ॐ परयन्त्रनाशिन्यै नमः ॐ परशुधारिण्यै नमः ॐ परकृत्यविध्वंसिन्यै नमः ॐ पाशिन्यै नमः ॐ पापज्ञे नमः ॐ पतिपत्न्यै नमः ॐ पतिताय नमः ॐ अपतिताय नमः ॐ पिशाच्यै नमः ॐ पिशाचघ्नै नमः ॐ पिशितासनतोषिताय नमः ॐ पानताय नमः ॐ पाणपात्राय नमः ॐ पाणदानरोद्यदाय नमः सिद्ध्यै नमः ॐ पीयूषायै नमः ॐ पूर्णाय नमः ॐ पूर्णमनोरथाय नमः ॐ अय नमः ॐ अय नमः ॐ पुण्याय नमः ॐ पुरायै नमः ॐ अजिलाय नमः ॐ पञ्चमघ्नाय नमः ॐ आम्यै नमः ॐ पञ्चरश्चिताय नमः ॐ पञ्चम्यै नमः ॐ पञ्चयामाय नमः परमाय नमः ॐ पञ्चदाय नमः ॐ पञ्चमप्रियाय नमः ॐ पञ्चमुद्राय नमः ॐ पुण्डरीकाय नमः ॐ पिङ्गलायै नमः ॐ पिङ्गलोचनायै नमः ॐ प्रियङ्गुमञ्जल्यै नमः ॐ पिण्यै नमः ॐ गुरुहस्ताय नमः ॐ पण्डिताय नमः ॐ पाण्डुरप्रभायै नमः ॐ प्रेतभोजिन्यै नमः ॐ oh, ेतासनाय नमः ॐ oh, प्रियानुस्ताय नमः ॐ oh, पाण्डुघ्यै नमः ॐ oh, पीतशापहाय नमः ॐ oh, फलिन्य नमः ॐ फलधान्ये नमः ॐ oh, फलश्रिय oh, नमः ॐ oh, फणिभूषणाय नमः ॐ oh, भूत्कारकालिण्यै नमः ॐ oh, नमः कुल्ला यही नमः ओ, कुल्ला अमूजासना नमः ओ, विरंगा नमः ओ, स्पीतमध्ये नमः ओ, स्पीत नमः ओ, स्पीति नमः ओ, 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 वनमाया नमः ओ, भलारात्रि नमः ओ, बलिन्य नमः ओ, बालाभुष्टिकर्णे नमः न्यै नमः ॐ वेणुमाध्याय नमः ॐ वनचर्यै नमः ॐ वीराय नमः ॐ वनमालिन्यै नमः ॐ वन्य नमः वन्राक्षै नमः नविमोदिन्यै नमः ॐ विजयिन्यै नमः विद्यायै नमः विद्याप्रदाय नमः ॐ विद्याबोहिन्यै नमः ॐ वेदावर्याय नमः ॐ मेन्यै नमः ॐ मेघदाय नमः ॐ वेगबलायै नमः ॐ मेदायिन्य नमः ॐ बुधमात्रे नमः वनमालावत्यै नमः ॐ पराय नमः ॐ वरदायै नमः ॐ वसुभारसायै नमः ॐ वारुण्यै नमः ॐ दीणाय नमः ॐ वीणावादतत्पराय नमः दिनोदिन्यै नमः ैष्णव्यै नमः हो विष्णुवल्लभायै नमः हो विद्यायै